नमो नमः। अजयं भारतम् इति वार्तावाहिन्यां समेषां स्वागतम्। अद्यतन अस्माकं चर्चाविषयः दक्षिणकोरियीयसंस्कृतेः विश्वदेशेषु प्राबल्यम् इत्यंशे ईषद्विचारयामः वयम्। सर्वादौ तु वैश्विकदेशेषु एकस्य साम्राज्यस्य आधिपत्यम् अन्योपरि कथं प्रचलति इति परिशीलयामश्चेत् तत्र द्विधा प्रवृत्तिर्दृश्यते। प्रथमतया कश्चन आर्थिकस्तरेण वा सैन्यबलेन प्रबलः देशः ततोपि अवरं देशं प्रहरति। तादृशदेशं वा देशान् वा युद्धादिषु परित्यज्य तत्रस्थ पालनायन्त्राङ्गं स्वायत्तीकरोति, स्वनियन्त्रणे स्थापयति। स्थानिकान् स्वनीतिभिः तदा बलवान् देशः बध्नाति। यदि प्रजाः प्रतिभटनं कुर्वन्ति तदा प्रजाः तान् जनान् शोषयित्वा दमयति। अस्मिन् क्रमे स्थानिकप्रजानां संस्कृतिं विधानानि अविगणय्य स्वेच्छया यथामति परिपालनं करोति बलवान्। अस्य उदाहरणं मुघल् चक्रवर्तिनां तदनु प्रवृत्त आङ्ग्लेयानां च भारते प्रवेशः, तेषां परिपालनं च। वीरभोग्या वसुन्धरा इति खलु उच्यते। किन्तु तदतिरिच्यापि द्वितीयम् एकं विधानं वर्तते, यत्र तावत् प्रजाः स्वीयां संस्कृतिं परित्यज्य अन्यदेशीयानां जीवनविधानेन प्रभाविताः सन्तः स्वयं तेषां वेशभूषादि, खानपानादि, दैनन्दिनजीवनव्यवहारादिपद्धतिषु अनुकुर्वन्ति। अन्यदेशस्य भाषासाहित्यादिविषयेषु रुचिं प्रवर्धयन्ति, तान् प्रपठ्य तद्गतसंस्कृतिम् अभिस्वीकुर्वन्ति। अस्य उदाहरणत्वेन भारतीयैः समाधृता पाश्चात्यसंस्कृतिः। अस्माकं भारतीयानां वस्त्रधारणं वा अन्नपानादिव्यवहाराः पाश्चात्यैः अत्यन्तं भिन्नाः। अस्माकं देशे निवासयोग्यानुरूपाः भवन्ति, किन्तु अत्र निवसन्तोपि जनाः वैदेशिकानां संस्कृतिरेव श्रेष्ठा इति विश्वसन्ति, मानसिकपराधीनता एकया रीत्या। अयं परिणाम एव अन्यदेशस्य साफ्ट् पवर् इत्युच्यमाना नम्रशक्तिः एकस्य देशस्य भवति। एतादृशी नम्रशक्तिरेव अधुना प्रपञ्चदेशेषु दक्षिणकोरियादेशस्य दृश्यते इति। तत् कथमिति जानीमो वयम्। हल्यु HALLYU अस्य पदस्य उच्चारणं कथं करणीयम् इति न जाने अहं, किन्तु तादृशः कश्चन शब्दः वर्तते। तदधुना प्रपञ्चदेशेषु प्रयुज्यमाण सुप्रसिद्धविनूतन अस्य पदस्य को अर्थः? अयं चीनीयभाषायां मैण्ड्रिन् भाषायां कोरियन् वेव्, कोरियन् कल्चर् बिकमिङ्ग् ग्लोबल् इति अर्थं द्योतयति इति। अर्थात् कोरियादेशीय तरङ्गः, अर्थात् कोरियादेशीया संस्कृतिः या अधुना वैश्विकदेशेषु प्रयुज्यमाना सन्दृश्यते, तस्य सम्बुद्धिं प्रकटयति। कोऽयं तरङ्गः, कस्मादागतः? के-ड्रामा, कोरियादेशीयनाटकानि एवं सम्बोध्यन्ते विविधदेशेषु। इमानि कोरियन् देशीयचलच्चित्राणि, तेषां नाटकानि अद्यत्वे विश्वस्तरे सुप्रसिद्धानि सन्ति। कोरियन् देशीयभाषा, संस्कृतिः, जीवनविधानानां ज्ञानेन विना अपि विविधदेशेषु असङ्ख्याकजनैः इमे चित्राणि प्रीत्या वीक्षमाणानि सन्ति। एतेषु भावावेशितकथाविशेषाः, कथाख्यानपद्धतिः, दृश्यानाम् अद्भुतसंरचना इत्यादि विशेषाः सन्त्येव, ये च दर्शकं समाकर्षन्ति।
अत्र विश्वस्तरे प्रसिद्धिः कीदृशी इति सांख्यकीयविश्लेषणं पश्यामः। अत्र 2019 एकोनविंशत्युत्तरद्विसहस्रतमे वर्षतः तदुत्तरम् अग्रिमसंवत्सरे 2020 विंशत्युत्तरद्विसहस्रतमवर्षपर्यन्तम् अर्थात् एकसंवत्सराभ्यन्तरे कोरीयनाटकानां वीक्षकसामर्थ्यं व्यूवर्शिप् इति यदुच्यते विशिष्य भारते समधिकम् अवर्धत इति। 2021 तमे वर्षे स्क्विड् गेम्स् इत्याख्या धारावाहिनी विश्वस्तरे 91 देशेषु प्रेक्षकाभिमानं प्राप्नोत् इति। 2020 तमवर्षे पैरासाइट इति चलचित्रेण कोरीयभाषाचलनचित्रेण 5 विभागेषु 5 डिफरेंट कैटेगरीज ऑस्कार पुरस्काराः जिताः। अनेन कोरियादेशीयानाम् एतेषां नृत्य संगीत नाटकादि कलाक्षेत्रे जनितस्य प्रभञ्जनस्य प्रभावः भारतीयसमाजेषु कीदृशः इति ईषत् अवलोकयामः। अधुना प्रपञ्चस्तरे कोरियदेशं प्रति गन्तुं तत्रस्थानां विविधप्रान्तविशेषाणाम् अवलोकनाय आसक्तिः अवर्धत इति। नैके यात्रिकाः देशमेनं पर्यटितुम् आगच्छन्तः सन्ति इति वार्ता। अनेन अस्य देशस्य आर्थिकप्रगतिः वर्धते। अधुना भारते विशेषतः यत्र कोरिया देशीय खाद्य वस्तूनि विक्रियन्ते तादृशानि उपाहारमन्दिराणि वा भोजनालयाः गणनीयसंख्यया अभूवन् इति वार्ता। यतोहि जनाः स्वीय अभिमाननटीनटैः एतादृश कोरियाभाषीयनाटकेषु यत् खाद्यम् आस्वादितं तदेव अनुभोक्तुम् उत्साहेन आयान्ति इति। एवञ्च कोरीयभाषायां भारतीयानां जिज्ञासा देहल्यां कोरिया कल्चरल सेंटर इंडिया इति संस्थया तद्भाषा पठनावकाशम् उपकल्पयितुं व्यवस्था काचित् कृता। वस्तुतः तत्र पञ्जीकरणाय अन्तर्जालमाध्यमेन उपकल्पितव्यवस्थायां प्रथमनिमेषद्वयाभ्यन्तरे विदिन् द फर्स्ट 2 minutes 600 याचिकाः आगताः। ततः परं ते यदा अनूहितप्रमाणेन अगणनीयाः अभूवन् याचिकाः तान् अर्थात् तादृशप्रमाणेन याचनाः आयान्ति इति अनूह्यरीत्या एवम् आगतानां याचिकानां व्यवस्थां कर्तुम् असमर्थाः सन्तः तं व्यवस्थामेव निरस्तीकृतवन्तः तत्संस्थाधिकारिणः इति श्रूयते। तदनु ते NCERT इति प्रभुत्वसंस्थाम् उपसर्प्य भारतीयनूतनविद्याविधानान्तर्गततया न्यू एजुकेशन पॉलिसी तदनुगुणतया एषा भाषा कोरीयभाषा भारतीयछात्रेभ्यः भाषापठनविकल्परूपेण प्रकल्पनीया इति सूचितवन्तः इति। एवं कोरीयदेशीया या संस्कृतिः वर्तते भाषा वा परिधानक्रमः इत्यादिषु नैकान् अंशान् अनुकर्तुं सिद्धाः सन्ति न केवलं भारतीयाः अपि तु विविधदेशीयाः प्रजाः स्वयम्। अस्य देशस्य अनेन प्रपञ्चस्तरे छविः वर्धते इत्यत्र नास्ति संशयः। अस्य परिणामस्य कारणानि ईषदन्विषामः। नवरसभरितेषु एतेषु नाटकेषु प्रादेशिकसंस्कृतिः न परित्यक्ता दृश्यते। अधिकतया एतेषु
पारिवारिकसम्बन्धाः भावात्मकसन्निवेशाः भारतीयान् अधिकतया आकर्षन्ति इति। भारते हिन्दी मराठी इति नैकासु प्रान्तीयभाषासु अपि नैकानि नाटकानि धारावाहिन्यः प्रायोजिताः विविधवाहिनीषु उपलभ्यन्ते, किन्तु यादृश्यः कथाः चीयन्ते अत्र कोरियीयनाटकरङ्गेण। भारतीयनाटकेषु अस्मत्संस्कृतेः प्रपञ्चनं भारतीयसंस्कृतेः प्रपञ्चनं कियद् भवति इति विषये नाधिकवक्तव्यस्य आवश्यकता वर्तते। अधुना एषा स्थितिर्वर्तते यत् विविधकोरियीयनाटकानां कथानां प्रतिलिप्यधिकारं प्राप्य भारतीयचित्रप्रायोजकाः ताः कथाः पुनः हिन्द्यादि प्रादेशिकभाषासु निर्माणं कुर्वन्तः सन्ति इति। एतानि चलच्चित्राणि धारावाहिन्यः लोकप्रसिद्धेः एतेषां कथम् इति कारणानि अवलोकयामः। एतानि चलच्चित्राणि अथवा धारावाहिन्यः निःशुल्कानि सन्ति। एतन्निमित्तं धनव्ययोऽपि नास्ति। गृहे एव उपविश्य तेषां रसानुभवः शक्यते इति एकं कारणम्। एवञ्च इमानि नाटकानि अनुवादं सम्प्राप्य विविधप्रादेशिकभाषासु अपि उपलभ्यन्ते। एवञ्च नाटकेषु या नाटकीयता आवश्यकी, कुशीलवानां भावप्रदर्शनं, कथानां सम्बद्धता रिलेटबिलिटी, सन्निवेशानां प्रकल्पनं, चित्राणां निर्माणम् इत्यादि सांकेतिक अंशाः अविस्मरणीय अनुभूतिं कल्पयन्ति वीक्षकानां मनस्सु इत्यस्त्येव। धारावाहिनीषु प्रत्येकं भागः काले समुपलभ्यते इत्यपि अत्र एकं कारणम् एतेषां प्रसिद्धेः। नाटकेषु एतेषु स्त्रीकथापात्राणि महिलाः अत्यन्तं दृढचित्ताः समर्थाः इतिवत् प्रदर्शयन्ति। लोकप्रियता अर्थात् लोकप्रियता यत् वर्धमाना वर्तते, विशिष्य महिला प्रेक्षकेषु, अत्र एतदपि एकं कारणं विशेषतः इति वक्तुं शक्यते। कदाचित् हालिवुड् इत्युच्यमाण अमेरिकीयचलच्चित्रक्षेत्रस्य प्रभावः विश्वस्तरे एवमेव आसीत्। न किञ्चित् शाश्वतम् इत्युक्तरीत्या तस्य स्थानमधुना कोरिया देशं स्व्यकरोदिति। अस्मिन् क्षेत्रे भारतीयानाम् अस्माकं परम्परा अत्यन्तं प्राचीना, अस्मत्साहित्यं गभीरं गहनं च। भारतस्यापि कदाचित् एतादृशी नर्मगर्भशक्तिः स्यात् विश्वस्तरे इति अभिलषामः। जय हिन्द।